देवं वहाम्या उजव्या हातामध्ये 2 पळ्या पाणी धरायचं पुरुषांनी स्त्रियांनी हात लावायचा विष्णुर्विष्णुर्विष्णु श्रीमद्भगवद्महापुरुषस्य विष्णोराज्ञा प्रवर्तमानस्य हत्या हरिहर ब्रह्मणाः विवरार्धे विष्णुदेव श्रीद्वाराः कल्पे वैवस्वन्तरे अष्टाङ्गुरे कलियुगे कलिप्रतिपदने भारतवर्षे भारतखण्डे शान्तिरापः शान्तिरोखदयाः शान्तेः वनर्मदयाः शान्तिर्निर्विघ्नः या सासरीवरती बोल पाणी भरून दाखवायचा ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय भारे उदरेण संसारे अनाथनाथे अंबे करुणा विस्तारे भारे वारे नामनाथे वारे भारे प्रणतो आला संगणे वारे जय जय Thank you.